नमस्ते प्रिय प्रेक्षकाः। अत्र अहं श्रीमद् वेदव्यासेन विरचितात् भगवद्गीतायाः अर्जुनविषादयोगमिति प्रथम अध्यायात् उद्धृतः 19 श्लोकः पठामि। सघोषो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्। अथ श्लोकस्य पदच्छेदः। सघोषः धार्तराष्ट्राणां हृदयानि व्यदारयत् नभः च पृथिवीं च एव तुमुलो व्यनुनादयन्। अथ श्लोकस्य अन्वयः। सः तुमुलः घोषः नभः च पृथिवीं च एव व्यनुनादयन् धार्तराष्ट्राणां हृदयानि व्यदारयत्। अथ अस्य श्लोकस्य सारांशः। राजानं धृतराष्ट्रं प्रति सञ्जयः इत्थं ब्रवीति। हे राजन्, तेषां पाण्डवानां शङ्खानां तुमुलानि निनादानि आकाशं भूमिं च विशेषेण नादयन्ति दुर्योधनादि कौरवानां हृदयानि अभिन्दन् च। धन्यवादः।